आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यस्याराहवे केतवे नमः जपाकुसुमसङ्काशं काश्चपेयं महाद्युतिं तमूरिं सर्वपापग्नं प्रणतोऽस्मि दिवाकरं दधिशङ्कतुषारापां क्षीरोदार्णवसम्भवम् नमामि शिनं सोमं शम्भोर्मकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकास्यामं प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च च गुरुं काञ्चनसन्निभं बुद्धिमन्त्रं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमावासं रविपुत्रं यमाग्रजम् छायामार्थाण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीरं चन्द्रादित्यविमथनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्